स्वाध्यायः परमं तपः। नमो नमः। भाषाप्रवेशपुस्तकस्य द्वितीयभागस्य सप्तमे पाठे अहं डॉक्टर आनन्दपण्ड्या भवतां हार्दं स्वागतं करोमि। प्रियछात्राः, अद्य वयं धूर्तसंहारः इति सप्तमपाठस्य विशेषणविशेष्यभावः इति विषयम् अधिकृत्य पठामः। सप्तमः पाठः धूर्तसंहारः विशेषणविशेष्यभावः। एतां घटनाम् उच्चैः पठत अवगच्छत च। बहूनां दुर्गाणां विजेता शिवराजः स्वकीयं बलं वर्धयति स्म। तस्य उग्रतेजसां दलपतीनां प्रकाशमानाः खड्गाः सर्वासु दिक्षु स्वातन्त्र्याय परिभ्रमन्ति स्म। स्वामिभक्ताः शिवराजसैनिकाः सूचितेषु दुर्गेषु व्याघ्रवत् आक्रम्यन्ति स्म। तेषां बलवद्भिः प्रहारैः विधर्मीयाणां मनोबलं प्रतिक्षणं क्षीयते स्म। शिवराजस्य पदे पदे वर्धमानं सामर्थ्यं दमयितुम् आदिलशाहस्य सेनापतिः अफजलखानः प्रतिज्ञाम् अकरोत्। तदनन्तरम् एव सः महतीं सज्जताम् आरब्धवान्। न केवलं तावत्, अपितु शिवराजं कपटस्नेहेन मारयितुं निश्चयं कृतवान्। ततः अफजलखानः निश्चिन्तेन मनसा शिवराजम् आक्रान्तुं तुळजापुरं प्रति प्रस्थितः। निबिडं जावळीवनं ससैन्यं प्रविश्य पर्वतमूषिकस्य शिवराजस्य ग्रहणं तु दुष्करम् एव। तर्हि का गतिः? सन्देहव्याजेन शिवराजस्य आह्वानं करणीयम्। तेन अग्रिमं कार्यं सुकरं भवेत् इति खानः चिन्तितवान्। सः दूतमुखेन शिवराजेन मेलितुम् इच्छां प्रदर्शितवान्। राजनीतिज्ञः शिवराजः अपि वयोवृद्धं ज्ञानवृद्धं गोपीनाथवर्यं राजदूतरूपेण खानं प्रति प्रेषितवान्। सः गत्वा निवेदितवान्, खानवर्य, भवान् अस्मदीयं महाराजं सन्ध्यर्थम् आहूतवान् इति परमा दयालुता। भवतः पराक्रमः अग्नितुल्यः। तेनैव अखिलस्य भूमण्डलस्य शोभा वर्धिता अस्ति। किन्तु अत्र आगन्तुं तस्य महत् भयं वर्तते। अतः भवान् एव जावळीप्रदेशं समागत्य महाराजाय अभयं दातुम् अर्हति इति। दूतस्य तथाविधं वचनं श्रुत्वा खानः जावळीप्रदेशे मेलनम् अङ्गीकृतवान्। ससैन्यं प्रस्थितः सः प्रतापदुर्गात् अनतिदूरे शिबिरं स्थापितवान्। शिवखानयोः मेलनस्थानं शिबिरात् दूरे उत्तुङ्गस्य दुर्गस्य अधः एकस्मिन् पटगृहे निश्चितम्। रात्रिः अतीता, सूर्योदयः जातः। भवानीभक्तः शिवराजः लौहमयं दृढं कवचं, तीक्ष्णानि व्याघ्रनखानि, रक्तं शिरस्त्राणं, तीक्ष्णं
कृपाणं च धृत्वा अफजलेन मेलितुं प्रस्थितः। आगतं शिवराजं दृष्ट्वा अफजलः प्रसन्नः अभवत्। सः स्वस्थानात् सहसा उत्थितः। एषः शिवराजः अबुधः अस्ति इति चिन्तयन् सः तं विविधानि मधुराणि वचनानि उक्तवान्। धीरः शिवराजः अपि तस्य छलयुक्तवचनानि अवगतवान्। अफजलः समक्षं स्थितं शिवराजम् आलिङ्गितुं दीर्घौ हस्तौ प्रसारितवान्। अफजलः स्थूलः उन्नतः च। राक्षसदेहस्य अफजलस्य पुरतः शिवराजः वामनः दृश्यते स्म। घोरमुखः खानः सुदर्शनं शिवराजं झटिति आलिङ्गितवान्। शिवराजस्य शिरः अफजलस्य विशालम् उरः अस्पृशत्। दुष्टाशयः खानः सदपि शत्रुकर्षणं शिवराजं कण्ठे गृहीत्वा गुप्तरूपेण स्थापितया छूरिकया घातयितुं विफलं प्रयत्नं कृतवान्। शिवराजस्य कवचं छिन्नं जातं। विद्युद्वेगः शिवराजः अपि स्वकीयेन दीर्घेण कृपाणेन खानस्य उदरं विदारितवान्। हतोऽहं वञ्चितोऽहम् इति उच्चैः क्रन्दन् मूर्तिभञ्जकः खानः छिन्नः वृक्षः इव भूमौ पतितः। भृशं पीडितः गतप्रभः सः क्षणार्धेन मृतः। चिरप्रवृद्धं पापं शान्तम् अभवत्। नैकदुर्गविजेतारं धर्मकण्टकनाशकं वन्देऽहं शिवराजं तं खानोदरविदारकम्। प्रियछात्राः, वयम् इदानीं सप्तमे पाठे विशेषविशेषणभावं पठितवन्तः। भवतां पुस्तके स्थूलाक्षरैः टङ्किताः शब्दाः वर्तन्ते। ते एव विशेषविशेषणभावाः सन्ति। तेषां विषये अधिकम् अभ्यासं कुर्मः। तर्हि आगच्छन्तु अभ्यासं प्रति गच्छामः। पठत अवगच्छत च। स्थूलः गजः। विशालं गृहं। सुन्दरी महिला। अस्मिन् विषये एकः प्रसिद्धः श्लोकः वर्तते। यल्लिङ्गं यद्वचनं या च विभक्ति विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्ति विशेषणस्य। प्रियछात्राः, अत्र नियमः वर्तते। यदि विशेष्यस्य लिङ्गं पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे भवति तर्हि विशेषणस्यापि लिङ्गं पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे भवति। तद्वत् विशेष्यस्य वचनं एकवचनं, द्विवचनं, बहुवचनं भवति। तद्वत् यथाक्रमं विशेषणस्यापि एकवचनं, द्विवचनं, बहुवचनं भवति। तद्वत् विशेषस्य विभक्तिः प्रथमा,
द्वितीयादयः भवन्ति तद्वत् विशेषणस्यापि विभक्तयः तद्वत् भवन्ति। अत्र स्थूलत्वं विशालत्वं सुन्दरित्वं च विशेषताः सन्ति। विशेषतां यत् पदं सूचयति तत् विशेषणम्। स्थूलः विशालं सुन्दरी इत्येतानि विशेषणानि यस्य विशेषतया उच्यते तत् पदं विशेष्यं। गजः गृहं महिला इत्येतानि विशेष्याणि। यथा अत्र उदाहरणानि प्रदत्तानि सन्ति। विशेषणं विशेष्यं श्वेतं वस्त्रं, नूतना शाटिका, कृशा बालिका, उत्तमा लेखनी, मधुरं फलं, दीर्घः मार्गः, गभीरः सागरः, प्रसिद्धा कथा, चतुरः छात्रः, निर्मलः आकाशः, विशालं भवनं, दिव्यम् औषधम्। छात्राः शाटिका कीदृशी अस्ति? शाटिका नूतना अस्ति। अतः विशेष्यं किं? शाटिका इति विशेष्यं। नूतना तस्य विशेषणं। नूतना का? नूतना शाटिका। अतः अत्र अस्माभिः अवगन्तव्यं विशेष्यं किं, तस्य विशेषणं किम् इति सामान्यरूपेण अस्माभिः ज्ञातव्यम्। प्रियछात्राः, प्रथमाभ्यासे उल्लिखितम् अस्ति यत् उदाहरणानुसारं विशेषणविशेष्ययोः अङ्कनं कुरुत। अत्र उदाहरणे प्रदत्तम् अस्ति यत् सुन्दरं चित्रम्। अत्र विशेषणं विशेष्यं च ज्ञातव्यम्। तद्वत् श्रद्धेयः पुरुषः। अत्र विशेषणं किमस्ति एवं विशेष्यं किमस्ति तदस्माभिः ज्ञातव्यम्। श्रद्धेयः इति विशेषणं, पुरुषः तस्य विशेष्यं। पुरुषः कीदृशः अस्ति? पुरुषः श्रद्धेयः अस्ति। श्रद्धेयः कः? श्रद्धेयः पुरुषः। दीर्घा नासिका। नासिका कीदृशी अस्ति? नासिका दीर्घा अस्ति। अतः नासिकायाः विशेषणम् अस्ति दीर्घा। मनोहरं दृश्यं। दृश्यं कीदृशम् अस्ति? मनोहरम् अस्ति। वामनः युवकः। युवकस्य विशेषणं वामनः। बुद्धिमती बालिका। बालिका कीदृशी अस्ति? बालिका बुद्धिमती अस्ति। श्वेतं पुष्पं। पुष्पं कीदृशम् अस्ति? पुष्पं श्वेतम् अस्ति। अतः पुष्पस्य विशेषणं श्वेतं। पीतम् इत्यादयः भवन्ति। नायकः प्रसिद्धः। वस्तुतः नायकः प्रसिद्धः एव भवति। अतः नायकस्य विशेषणं किं भवति? प्रसिद्धः इति। नूतना लेखनी। लेखनी कीदृशी अस्ति? लेखनी नूतना अस्ति। विशालं नगरं। यथा कर्णावती महानगरम् अस्ति, कथमस्ति? विशालं नगरं। पुरातनः ग्रन्थः। ग्रन्थः कीदृशः अस्ति? ग्रन्थः पुरातनः अस्ति। कृशा महिला। महिला कीदृशी अस्ति? महिला कृशा अस्ति। कृशा का अस्ति? कृशा महिला अस्ति। अतः महिला इति विशेष्यं, कृशा इति तस्या विशेषणम्। अनन्तः आकाशः। आकाशः कीदृशः अस्ति? आकाशः अनन्तः अस्ति। प्रियछात्राः, अत्रावधेयं
विशेषणस्य विशेष्यस्य च सम्बन्धः एव विशेषणविशेष्यभावः। अस्मिन् पाठे स्थूलाक्षरैः मुद्रितानां शब्दानां विशेषणविशेष्यभावः अस्ति। अस्माभिः स्थूलाक्षरैः पाठे लिखिताः शब्दाः दृष्टाः। ते शब्दाः अत्र प्रदत्ताः सन्ति। यथा बहूनां दुर्गाणां। स्मर्यते खलु? बहूनां दुर्गाणां विजेता शिवराजः। पुनः उग्रतेजसां दलपतीनां सर्वासु दिक्षु सूचितेषु दुर्गेषु वर्धमानं सामर्थ्यं निश्चिन्तेन मनसा अस्मदीयं महाराजं स्वकीयं बलं प्रकाशमानाः खड्गाः स्वामिभक्ताः शिवराजसैनिकाः बलवद्भिः प्रहारैः महतीं सज्जतां ज्ञानवृद्धं गोपीनाथवर्यं परमा दयालुता इत्यादीनि उदाहरणानि पाठे प्रदत्तानि सन्ति। भवन्तः कृपया अवलोकयन्तु। इतोपि अवधेयं विशेषणविशेष्यभावविषये स्मर्तव्याः केचन अंशाः सन्ति। प्रायः विशेषणवाचकानां शब्दानां प्रयोगः त्रिषु लिङ्गेषु अपि भवति। यथा उत्तम इति प्रातिपदिकम् अस्ति। अस्य पुल्लिङ्गे उत्तमः, स्त्रीलिङ्गे उत्तमा, नपुंसकलिङ्गे उत्तमम्। यथा उत्तमः बालकः, उत्तमा बालिका, उत्तमं पुस्तकम्। तद्वत् सुन्दर इति प्रातिपदिकम् अस्ति। सुन्दरः ग्रामः, ग्रामः कीदृशः? ग्रामः सुन्दरः। सुन्दरी नगरी, नगर्याः विशेषणम् अस्ति सुन्दरी। सुन्दरं वनं। तद्वत् समीचीन इति प्रातिपदिकस्य समीचीनः ग्रन्थः, ग्रन्थस्य विशेषणम् अस्ति समीचीनः। समीचीनस्य विशेष्यम् अस्ति ग्रन्थः। समीचीना कृतिः, समीचीनं पुस्तकम्। विशेष्यवाचकशब्दस्य यत् लिङ्गं तदेव लिङ्गं विशेषणवाचकशब्दस्यापि भवति। यथा समीचीनः बालकः, समीचीना बालिका, समीचीनं पुस्तकं। महान् सन्तोषः, महती श्रान्तिः, महत् दुःखम्। प्रिय छात्राः, पाठस्य द्वितीयाभ्यासं पठामः। उदाहरणानुसारं विशेष्यस्य लिङ्गानुसारं विशेषणस्य प्रयोगं कुरुत। अत्र विशालम् इति प्रातिपदिकं प्रदत्तम् अस्ति। तस्य समीपे शब्दाः सन्ति। अतः भवनम्। अतः कथं भवति? विशालं भवनं। मार्गः, विशालः मार्गः। विशाला वापी। छात्राः, अत्र पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे उदाहरणानि सन्ति। विशालं भवनं, विशालः मार्गः, विशाला वापी। यदि विशेष्यं पुल्लिङ्गे अस्ति चेत् पुल्लिङ्गे एव विशेषणं भवति। स्त्रीलिङ्गे अस्ति तर्हि स्त्रीलिङ्गे, नपुंसकलिङ्गे अस्ति तदानीं विशेषणं
नपुंसकलिङ्गे रेव भवति। तद्वत् इतोपि अग्रे पश्यामः। स्वच्छ इति प्रातिपदिक अस्ति। वस्त्रं, कूपी, दर्पणः इत्यादयः शब्दाः सन्ति। स्वच्छं वस्त्रं नपुंसकलिङ्गे, स्वच्छा कूपी स्त्रीलिङ्गे, स्वच्छः दर्पणः इति पुल्लिङ्गे। तद्वत् समृद्धस्यापि पश्यामः। समृद्धः ग्रामः इति पुल्लिङ्गे, समृद्धा विपणिः इति स्त्रीलिङ्गे, समृद्धं वनम् इति नपुंसकलिङ्गे भवति। एवं रूपेण महत् इत्यस्यापि पश्यामः। महान् पराक्रमः, महत् धैर्यं, महती शक्तिः। इतोपि अग्रे पश्यामः प्राचीन इति प्रातिपदिकस्य। तर्हि प्राचीना पेटिका, प्राचीनं भवनं, प्राचीनः ग्रन्थः। अतः ग्रन्थः इति शब्दः पुल्लिङ्गे अस्ति, अतः प्राचीनः। भवनम् इति नपुंसकलिङ्गे अस्ति, अतः प्राचीनं भवनं। पेटिका इति स्त्रीलिङ्गे अस्ति, अतः प्राचीना पेटिका। प्रिय छात्राः, अत्र सामान्यरूपेण अस्माभिः यदवधेयं विशेषणस्य यल्लिङ्गम् अस्ति तदाधारेण विशेषस्य भवति तथा न। विशेष्यस्य यल्लिङ्गं भवति तदाधारेण विशेषणस्य लिङ्गं भवति। प्रिय छात्राः, पाठस्य तृतीयम् अभ्यासं पठामः। विशेष्यस्य वचनानुसारं विशेषणस्य प्रयोगं कुरुत। यथा पक्वं फलं, पक्वे फले, पक्वानि फलानि। अस्माभिः द्वितीये अभ्यासे पठितं यद् विशेष्यस्य यल्लिङ्गं भवति तदनुगुणं विशेषणस्यापि लिङ्गं भवति। यदि विशेष्यः पुल्लिङ्गे तर्हि विशेषणम् अपि पुल्लिङ्गे भवति इति सामान्यरूपेण। परम् अत्र इतोपि वैशिष्ट्यं वर्तते। यदि विशेष्यं पुल्लिङ्गे अस्ति अथ च एकवचने अस्ति चेत् तस्य विशेषणं पुल्लिङ्गे अथ च एकवचनेरेव भवति। तद्वत् विशेष्यं पुल्लिङ्गे अथ च द्विवचने अस्ति चेत् तस्य विशेषणम् अपि पुल्लिङ्गे द्विवचनेरेव भवति। तद्वत् बहुवचनस्यापि विषये यथा अत्र उदाहरणानि प्रदत्तानि सन्ति। पक्वं फलं, फलं कीदृशम् अस्ति? पक्वम् अस्ति, अतः फलस्य विशेषणं यदस्ति पक्वं। फलं, फले, फलानि इति फलशब्दस्य रूपाणि भवन्ति, अतः फलम् इति प्रथमा एकवचनस्य रूपं नपुंसकलिङ्गे, अतः पक्वं फलं। पक्वे फले इति द्विवचने, पक्वानि फलानि इति बहुवचनस्य। तर्हि फलशब्दस्तु वस्तुतः नपुंसकलिङ्गेरेव भवति। तर्हि पक्वं फलानि इति न वक्तव्यं, पक्वानि फलानि। बहुवचनम् अस्ति चेत् बहुवचनरूपेणेव तस्य विशेषणं भवेत् इति। इतोपि रिक्तस्थानानि सन्ति, भवन्तः पश्यन्तु। अत्र घटी इति प्रातिपदिकम् अस्ति, तस्य रूपाणि घटी, घट्यौ, घट्यः एवं रूपेण भवन्ति। अतः शोभन
इति प्रातिपदिकम् अस्ति, तर्हि तस्य विशेषणत्वेन प्रयोगः कर्तव्यः। तर्हि पश्यामः कथं भवति। शोभना घटी स्त्रीलिंगे अस्ति खलु, अतः शोभना घटी, शोभने घट्यौ, शोभनाः घट्यः। तद्वत् आकर्षकः स्यूतः, आकर्षकौ स्यूतौ, आकर्षकाः स्यूताः। तत्पुल्लिंगस्य उदाहरणं दृढं सूत्रं, दृढे सूत्रे, दृढानि सूत्राणि। एवं रूपेण लता विषये पश्यामः। मृदुला लता, मृदुले लते, मृदुलाः लताः। शान्तः आश्रमः, शान्तौ आश्रमौ, शान्ताः आश्रमाः। नव्या लेखनी, नव्ये लेखन्यौ, नव्याः लेखन्यः। विमलं युतकं, विमले युतके, विमलानि युतकानि। निम्नः गर्तः, निम्नौ गर्तौ, निम्नाः गर्ताः। कृष्णं फलकं, कृष्णे फलके, कृष्णानि फलकानि। तर्हि छात्राः अत्र सामान्यतया अस्माभिः अवधेयं यद् यदि एकवचने विशेष्यम् अस्ति चेत् तस्य विशेषणं सर्वदा एकवचनेरेव भवति। यदि पुल्लिंगे अस्ति चेत् पुल्लिंगः, स्त्रीलिंगे अस्ति चेत् स्त्रीलिंगः, नपुंसकलिंगे अस्ति चेत् नपुंसकलिंगे तथा भवति। तद्वत् एकवचने, द्विवचने एवं बहुवचनेपि तद्वदेव भवति। अस्य सारगर्भितसूत्रं यदस्ति, यथा विशेष्यमस्ति तद्वदेव तस्य विशेषणमेव भवेत् इति सामान्यः नियमः। प्रिय छात्राः, वयं तृतीये अभ्यासे अधीतवन्तः यत् विशेष्यस्य एकवचनम् अस्ति चेत् विशेषणस्य एकवचनं भवति, विशेष्यस्य द्विवचनं चेत् विशेषणस्य अपि द्विवचनम्। एवं रूपेण इदानीं विभक्ति विषये पश्यामः। अतः आगच्छन्तु अस्य पाठस्य चतुर्थम् अभ्यासं पठामः। विशेषस्य या विभक्तिः सा एव विभक्तिः विशेषणस्यापि भवति। पुल्लिंगे पश्यामः। प्रथमा, द्वितीया, तृतीया दीनाम् उदाहरणानि सन्ति। श्रेष्ठः युवकः अस्ति, श्रेष्ठं युवकम् अभिनन्दामः, श्रेष्ठेन युवकेन सह चर्चां कुर्मः, श्रेष्ठाय युवकाय उपायनं दद्मः, श्रेष्ठात् युवकात् नीतिकथां शृणुमः, श्रेष्ठात् युवकात् नीतिकथां शृणुमः, श्रेष्ठस्य युवकस्य विचाराः उदात्ताः सन्ति, श्रेष्ठे युवके जनाः स्निह्यन्ति। प्रिय छात्राः, अत्र वैशिष्ट्यं वर्तते। युवकः यदा प्रथमा विभक्त्याम् अस्ति तदानीं तस्य विशेषणमपि प्रथमा विभक्त्यामेव भवति। यथा श्रेष्ठः युवकः, श्रेष्ठं युवकं, श्रेष्ठेन युवकेन इत्यादीनि। अतः सामान्यतया अत्रावधेयं यद् विशेष्यस्य यल्लिङ्गं यद्वचनं पुनश्च या च विभक्तिः तदेव विशेषणस्यापि भवति। आगच्छन्तु स्त्रीलिंग उदाहरणानि पश्यामः। श्रेष्ठा धेनुः चरति,
श्रेष्ठां धेनुं भवान् चारयतु। श्रेष्ठया धेन्वा सह वत्सः चरति। श्रेष्ठायै धेन्वै तृणं ददाति। श्रेष्ठायाः धेन्वाः क्षीरं लभ्यते। श्रेष्ठायाः धेन्वाः वर्णः कपिलः अस्ति। श्रेष्ठायां धेन्वां विशिष्टाः गुणाः सन्ति। इत्यादीनि उदाहरणानि स्त्रीलिंगे वर्तन्ते। एवं रूपेण नपुंसकलिंगस्यापि उदाहरणानि पश्यामः। श्रेष्ठं कार्यं तत्। अत्र कार्यं यदस्ति तद् विशेष्यं, तस्य विशेषणं श्रेष्ठं। तद्वत् श्रेष्ठं कार्यं कुरुत। प्रिय छात्राः, अत्र प्रथमा एवं द्वितीया विभक्तौ संशयः भवति खलु। श्रेष्ठं कार्यम् इति प्रथमा विभक्तेः उदाहरणम्, अथ च श्रेष्ठं कार्यम् इति द्वितीया विभक्तेरपि उदाहरणं। तर्हि तत् कथम्? अतः नपुंसकलिंगे प्रथमा एवं द्वितीया विभक्तौ रूपाणि सदृश्यानि भवन्ति। अतः श्रेष्ठं कार्यं प्रथमायामपि श्रेष्ठं कार्यं द्वितीयायामपि एवं रूपेण। अस्तु, अग्रे गच्छामः। श्रेष्ठेन कार्येण एव यशः भवति। श्रेष्ठाय कार्याय समयं दद्मः। श्रेष्ठात् कार्यात् मा विरम। श्रेष्ठस्य कार्यस्य सत्फलं भवत्येव। श्रेष्ठे कार्ये रता भवामः। सत्यं खलु, अस्माभिः सर्वदा श्रेष्ठे कार्ये रताः भवितव्यम्। अस्तु, उदाहरणानुसारं विभिन्नविभक्तिषु विशेषणविशेष्यभावस्य एकवचने अभ्यासं कुरुत। अत्र प्रथमा विभक्तिः, द्वितीया विभक्तिः इत्यादयः सन्ति। अत्र द्वे प्रातिपदिके स्तः, प्राचीन अथ च देवालय। अतः अस्य प्रयोगः कर्तव्यः। कथं भवति? प्राचीनः देवालयः। वस्तुतः देवालयः इति विशेष्यं, देवालयस्य यद् विशेषणम् अस्ति तद् प्राचीनः, पुल्लिङ्गे खलु। देवालयम्, अतः देवालयं प्राचीनम्। अतः कथं वक्तव्यं? प्राचीनं देवालयम्। अत्रापि सामान्यनियमः अस्माभिः अवधेयः यत् अत्र सामान्यरूपेण अस्माभिः अवधेयं यत् विशेषणस्य उच्चारणम् आदौ कर्तव्यं, ततः परं विशेष्यस्य। यथा प्राचीनः देवालयः, प्राचीनं देवालयं। तृतीया विभक्तौ प्राचीनेन देवालयेन, प्राचीनाय देवालयाय, प्राचीनात् देवालयात्, प्राचीनस्य देवालयस्य माहात्म्यं वर्तते। एवं रूपेण वाक्यसंरचना अपि कर्तुं शक्यते। प्राचीने देवालये देवाः निवसन्ति। एवं रूपेण प्रिय छात्राः, अस्माभिः यदवधेयं विशेषस्य यल्लिङ्गं यद्वचनम् एवं या च विभक्तिः भवति तदनुगुणं विशेषणस्यापि वचनं लिङ्गम् अथ च विभक्तिः भवति। अग्रे गच्छामः। अग्रे पश्यामः प्राचीन अथ च नगरी
इति पुस्तके उल्लिखितम् अस्ति। अतः पश्यामः, प्राचीना नगरी, नगरी वस्तुतः स्त्रीलिंगे, अतः विशेष्यरूपेण नगरी अस्ति, अतः तस्य विशेषणं किं भवति? प्राचीना नगरी। प्राचीनां नगरीं द्वितीयायां खलु, प्राचीनया नगर्या इति तृतीयायां, प्राचीनायै नगर्यै, प्राचीनायाः नगर्यायाः, प्राचीनायाः नगर्यायाः, प्राचीनायां नगर्याम् इत्यादि उदाहरणानि स्त्रीलिंगे वर्तन्ते। एवं रूपेण प्राचीन इति प्रातिपदिकं स्वीकृत्य नपुंसकलिंगस्यापि उदाहरणानि पश्यामः। तर्हि अत्र भवनम् इति नपुंसकलिंगे भवति। यदि भवनम् इति विशेष्यं नपुंसकलिंगे वर्तते तर्हि तस्य विशेषणम् अपि नपुंसकलिंगे एव आगच्छति। अतः पश्यामः, प्राचीनं भवनं, प्राचीनं भवनं प्रथमा अथ च द्वितीया विभक्तौ समानोदाहरणौ स्तः। प्राचीनेन भवनेन, प्राचीनाय भवनाय, प्राचीनात् भवनात्, प्राचीनस्य भवनस्य, प्राचीने भवने। प्रिय छात्राः, अत्र अस्माभिः सामान्यतया नियमः अवगतः यत् विशेष्यस्य यल्लिङ्गम् अस्ति, पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गं, पुनश्च यद् वचनम् अस्ति, एकवचनं, द्विवचनं, बहुवचनं, पुनश्च या विभक्ति अस्ति प्रथमा द्वितीयादयः, तदाधारेणेव विशेषणस्यापि लिङ्गं, वचनम् अथ च विभक्तिः भवति। प्रिय छात्राः, पाठस्य पंचमम् अभ्यासं पठामः। उदाहरणानुसारम् उचितेन विभक्तिरूपेण वाक्यनिर्माणं कुरुत। अत्र उदाहरणरूपेण उत्तमः बालकः अस्ति, तम् आह्वयतु। तर्हि उत्तमं बालकम् आह्वयतु एवं रूपेण अन्येषां कर्तव्यम्। प्रथमम् अस्ति उन्नतः शाखी अस्ति, कपिः तम् आरोहति। तर्हि कथं कर्तव्यम्? उन्नतं शाखीं कपिः आरोहति। श्रेष्ठः विद्वान् अस्ति, छात्राः तस्मात् शास्त्रं पठन्ति। श्रेष्ठात् विदुषः छात्राः शास्त्रं पठन्ति। निर्दयः पुरुषः अस्ति, तस्मै सर्वे क्रुध्यन्ति। निर्दयाय पुरुषाय सर्वे क्रुध्यन्ति। उत्तङ्गः गिरिः अस्ति, तस्य नाम हिमवान्। उत्तुङ्गस्य गिरेः नाम हिमवान् अस्ति। गभीरः कूपः अस्ति, ततः जलम् उद्धरन्ति। गभीरात् कूपात् जलम् उद्धरन्ति। प्रशान्तः ग्रामः अस्ति, तस्मिन् जनाः निवसन्ति। प्रशान्ते ग्रामे जनाः निवसन्ति। सुदीर्घः पन्थः अस्ति, तेन वाहनानि गच्छन्ति। सुदीर्घेण पथा वाहनानि
गच्छन्ति। धीमती युवती अस्ति तस्यै पारितोषिकं दद्मः। धीमतः युवत्याः पारितोषिकं दद्मः। विशाला वाटिका अस्ति ततः पुष्पाणि मा चिन्वन्तु। विशालायाः वाटिकायाः पुष्पाणि मा चिन्वन्तु। अगाधा सरित् प्रवहति तस्यां बालाः तरन्ति। अगाधायां सरिति बालाः तरन्ति। धीरा बालिका अस्ति तया सह आचार्यः भाषते। धीर्या बालिकया सह आचार्यः भाषते। समीचीना लेखनी अस्ति भवान् तां क्रीणातु। भवान् समीचीनां लेखनीं क्रीणातु। महती विपत् भवति ईश्वरः तस्याः रक्षति। ईश्वरः महत्याः विपदः रक्षति। दिव्यं चक्षुः अस्ति पार्थः तेन विश्वरूपं दृष्टवान्। पार्थः दिवि चक्षुषा विश्वरूपं दृष्टवान्। रम्यं सरः अस्ति तत्र राजहंसाः विहरन्ति। रम्यां सरसि राजहंसाः विहरन्ति। अनन्तं वियत् अस्ति ततः मेघाः वर्षन्ति। अनन्तः वियतः मेघाः वर्षन्ति। कष्टकरं कर्म भवति तस्मात् विरमत। कष्टकरात् कर्मात् विरमत। उन्नतं भवनम् अस्ति जनाः तत्र गच्छन्ति। जनाः उन्नतं भवनं गच्छन्ति। घोरं काननम् अस्ति तस्मिन् केऽपि न सञ्चरन्ति। केऽपि घोरे कानने न सञ्चरन्ति। ज्ञानप्रदं संस्कृतम् अस्ति वयं तत् पठामः। वयं ज्ञानप्रदं संस्कृतं पठामः। एवं रूपेण अत्र उदाहरणानि प्रदत्तानि सन्ति। प्रियछात्राः, पाठस्य षष्ठमम् अभ्यासं पठामः। अत्र अस्माभिः वाक्यरचना करणीया। अहम् इति लिखितम् अस्ति। पुनश्च अत्र प्रातिपदिकानि सन्ति दीर्घ, मलिन, चतुर इत्यादयः। पुनश्च पाठं पठामि, वस्त्राणि प्रक्षालयामि एवं रूपेण वर्तते। तर्हि कथं कर्तव्यम्? अहं दीर्घं पाठं पठामि इति उदाहरणरूपेण प्रदत्तम् अस्ति। इत्युक्ते अत्र ये प्रातिपदिकाः सन्ति तस्य विशेषणत्वेन प्रयोगः कर्तव्यः। विशेष्यरूपेण अत्र पाठं, वस्त्राणि, बालकौ इत्यादयः सन्ति। अस्तु तर्हि आगच्छन्तु वयं पश्यामः। अहं दीर्घं पाठं पठामि। अहं मलिनानि वस्त्राणि प्रक्षालयामि। अहं चतुरौ बालकौ पाठयामि। अत्र चतुरौ इत्युक्ते बुद्धिकौशल्येन युक्तः बालकः, न तु संख्यावाचकः। अहं कपिलाः धेनुः दोह्मि। अहं
स्नेहशीलेन मित्रेण सह क्रीडामि। अहम् उत्तमैः शिष्यैः सह शास्त्रचर्चां करोमि। अहं मधुरया भाषया कथाः श्रावयामि। अहं स्वकीयेन सङ्गणकेन कार्यं साधयामि। अहं निर्धनाय बालकाय पुस्तकं ददामि। अहं प्रियायै अम्बायै शाकानि ददामि। अहं रुग्णाय मित्राय औषधम् आनयामि। अहम् उन्नतात् वृक्षात् फलं चिनोमि। अहं कुशलायाः रमायाः बिभेमि। अहं गहनात् अरण्यात् पलायनं करोमि। अहं पवित्रायां गङ्गानद्यां स्नामि। अहम् आधुनिके समाजे उत्साहं पूरयामि। प्रिय छात्राः, एवं रूपेण भवन्तः वाक्यसंरचनां कुर्वन्तु। प्रिय छात्राः, पाठस्य सप्तमम् अभ्यासं पठामः। कोष्टकस्थानि विशेषणपदानि क्रमशः उपयुज्य विशेष्यपदानां लिङ्गवचनविभक्त्यनुगुणं वाक्यानि पूरयत। अत्र उदाहरणरूपेण प्रदत्तम् अस्ति, दुर्बलाः अपि जनाः सम्भूय महत् कार्यं साधयितुं शक्नुवन्ति। तद्वत् अग्रे पश्यामः। परीक्षायां श्रद्धावन्तः छात्राः उत्तीर्णाः भवन्ति, अलसाः अनुत्तीर्णाः भवन्ति। तृतीयं यदस्ति, भवन्तः ऋजुना मार्गेण गच्छन्तु, न तु वक्रेण मार्गेण। दृढेषु वृक्षेषु मृदुलानि कुसुमानि शोभन्ते। भारतं विशालं राष्ट्रं, नेपालं लघु राष्ट्रम्। भवन्तः दुष्टेभ्यः जनेभ्यः दूरे तिष्ठन्तु, साधुभ्यः जनेभ्यः न। अस्मिन् विषये एकं प्रसिद्धं सुभाषितम् अपि वर्तते। दुर्जनेन समं सख्यं वैरञ्चापि न कारयेत्, उष्णो दहति चाङ्गारः शीतः कृष्णायते करम्। सुभाषितस्य आशयः वर्तते, यथा अग्निखण्डः अर्थात् अंगारः यद् उष्णमस्ति तदानीं हस्तस्य ज्वलनं करोति, एवं यदा सः शैत्यं प्राप्नोति तदानीं हस्तं मलिनं करोति। अतः दुष्टाः तादृशाः सन्ति। अतः अस्माभिः किमुक्तं, भवन्तः दुष्टेभ्यः जनेभ्यः दूरे तिष्ठन्तु, साधुभ्यः जनेभ्यः न। साधुजनानां विषयेपि इतोपि एकं प्रसिद्धं सुभाषितं वर्तते। चन्दनं शीतलं लोके चन्दनादपि चन्द्रमा, चन्दनचन्द्रद्वयोर्मध्ये शीतला साधुसङ्गतिः। अर्थात् अस्मिन् संसारे यत्र शीतलता प्राप्यते नाम शान्तिः प्राप्यते तद् साधुसंगति द्वारा एव। अस्तु अग्रे गच्छामः। हे भगवन्, तादृशीं शक्तिं यच्छतु यया
सर्वं कार्यं साधयेयं। दीर्घं दण्डं कर्तयामि चेत् ह्रस्वौ दण्डौ सिद्ध्यतः। वृष्टौ कदाचित् उन्नतानां वृक्षाणां पतनं भवति, वामनानां न भवति। विनीताभिः बालिकाभिः सह क्रीड, न तु अविनीताभिः सह। स्वतंत्रता संग्रामे बहवः धीराः युवकाः प्राणार्पणं कृतवन्तः। दक्षाः गुरवः धीमद्भिः छात्रैः सह शास्त्रचर्चां कुर्वन्ति। वयं महान्तं परिश्रमं कृत्वा संस्कृतभाषां समग्रे विश्वे प्रसारयामः। सत्यं खलु? एतत्तु अस्माकं दायित्वमेव। सः कोमलाभ्यः लताभ्यः मनोहाराणि पुष्पाणि चिनोति। महतां जनानाम् उदात्ताः विचाराः भवन्ति। भवत्यः आपणं गत्वा सुन्दरीः समीचीनाः च लेखनीः क्रीणन्तु। छात्राः, अस्य पाठस्य अष्टमम् अभ्यासं पठामः। मञ्जूषायाः उचितानि विशेषणपदानि चित्वा कथां पूरयत। अत्र एका कथा प्रदत्ता अस्ति। एवं मञ्जूषायां पदानि सन्ति। तेषु युक्तं पदं चित्वा रिक्तस्थानेषु पूरणीयम्। अस्तु, वयं पठामः एवं रिक्तस्थानानि पूरयामः। कश्चन निष्ठुरः व्याधः आसीत्। सः समीपस्थं वनं गत्वा जालेन पक्षिणः गृहीत्वा तान् विक्रीय जीवति स्म। एकदा सः विशालं जालं प्रसार्य पक्षिणां ग्रहणं कुर्वन् आसीत्। तावता तीव्रा वृष्टिः सञ्जाता। समग्रम् अरण्यं जलमयम् अभवत्। सर्वे जीविनः भृशं पीडिताः अभवन्। व्याधः कस्यचन उन्नतस्य वृक्षस्य अधः उपविष्टवान्। तस्मिन् उन्नते वृक्षे कश्चन कपोतः पत्न्या सह वसति स्म। व्याधस्य दीनाम् अवस्थां दृष्ट्वा कपोती भर्तारम् अवदत्, भोः, एषः व्याधः महत्याम् आपदि स्थितः अस्ति। शरणागतानां रक्षणम् अस्माकं कर्तव्यम्। सः एव परमः धर्मः। अतः भवान् दुःखितस्य व्याधस्य रक्षणं करोतु इति पत्न्या प्रेरितः कपोतः कुतश्चित् शुष्कानि काष्ठानि आनीय अग्निं प्रज्वाल्य व्याधस्य शीतबाधां निवारितवान्। व्याधस्य महती बुभुक्षा आसीत्। सः कपोतम् आहारम् अयाचत। अतिथीनां सत्कारं श्रेष्ठं धर्मं मत्वा कपोतः अग्नौ पतित्वा मरणं प्राप्तवान्। व्याधः मृतस्य कपोतस्य पक्वं मांसं
खादित्वा बुभुक्षां निवारितवान्। तस्य मनः आर्द्रम् अभवत्। सः सर्वान् पक्षिणः जालात् मोचितवान्। ततः भर्तृविहीनं जीवनं व्यर्थं मत्वा कपोती अपि अग्नौ पतित्वा मरणं प्राप्तवती। एतत् विस्मयावहं दृश्यं दृष्ट्वा सः व्याधः स्वस्य घोराणि पापानि स्मरन् जन्म सफलं कर्तुम् इच्छन् अग्नौ आत्माहुतिं कृतवान्। क्षत्राव्यप्युचितं कार्यम् आतिथ्यं गृहमागते क्षेत्तुः पार्श्वगतां छायां नोपसंहरते द्रुमः। गृहम् आगतः जनः शत्रुः एव चेदपि तस्य उचितः अतिथिसत्कारः करणीयः। वृक्षः स्वस्य छेदनं कर्तुम् आगतस्यापि जनस्य छायां न निवारयति, अपि तु कल्पयति एव। पाठान्ते एका प्रसिद्धा सूक्तिः प्रदत्ता वर्तते। शठे शाठ्यं समाचरेत् इति। सम्पूर्णः श्लोकः एवमस्ति। कृते प्रतिकृतिं कुर्यात् विंसिते प्रतिहिंसितं तत्र दोषं न पश्यामि शठे शाठ्यं समाचरेत्। भावार्थः एवं वर्तते। यः शठः अर्थात यः दुष्टः अस्ति तेन सह दुष्टतया एव भाव्यम्। यः उपकृतिं कुरुते तस्मिन् अस्माभिः उपकारिभिर्भाव्यम्। यश्च अपकारः कुरुते तद्विषये अपकारो विधेयः। एवं यो यादृशः अस्ति तद्विषये अस्माभिः तादृशो भवितव्यम् इति नैव दोषः वर्तते। अर्थात दुष्टजने दुष्टता प्रदर्शनीया एव। धन्यवादः।